वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां सर्वेभ्यः हार्दं स्वागतं समर्पयामः। मम नाम जे रामकृष्णः इति तिरुपतिस्थराष्ट्रीय संस्कृतविद्यापीठस्य व्याकरणविभागे आचार्यः अस्मि। सम्प्रति लघुशब्देन्दुशेखरे स्त्रीप्रत्ययप्रकरणम् अवीभावप्रकरणं च समाश्रित्य यत् दशमं पत्रं प्रवर्तते तत्र अवीभावसमासप्रकरणे यथा सादृश्ये इति सूत्रार्थविचारः इत्येनम् अंशम् आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्याः अंशाः सन्ति यथा आदौ प्रस्तावना, ततः उपोद्घातः, यथा सादृश्ये इति सूत्रस्य लघुव्याख्यानं, प्रकृतसूत्रे अव्युत्पन्न यथा शब्दस्य ग्रहणम् इति निरूपणं, कैयटमत निराकरणं, प्रकृतसूत्र भाष्यग्रंथ परिशीलनं, नागेश सिद्धांत निरूपणम् इत्येते अंशाः अत्र प्रामुख्यं वहन्ति पाठे। अतीते पाठे अव्ययविभक्ति इत्यत्र वचनशब्दस्य कर्मसाधनत्वमुक्तं, विभक्तिशब्दः विभक्त्यर्थपरः इति निरूपितं, समीपार्थकत्वेपि समया आराद इत्यादि योगे तु समासाभावः उक्तः, अत्यये अर्थे अधीमम् इत्युदाहरणं न वक्तव्यं किन्तु निर्हिमम् इत्येव वक्तव्यं, वृत्तिकारोक्तदिशा इति तदेव समर्थितम्। अर्थाभाव इत्यत्र अर्थग्रहणप्रयोजनम्, अर्थम् अर्थं प्रति वाक्यस्य साधुत्वं, साग्न्यधीते इत्यत्र अधीते इति पदस्य आवश्यकता, पाठस्य सारः इत्येते अंशाः चर्चिताः। सम्प्रत्यस्मिन् पाठे यथा सादृश्ये इति सूत्रस्य लघुव्याख्यानं, यथा हरिस्तथा हरः इत्युदाहरणदर्शनं, यद्विशेषवान् हरिः तद्विशेषवान् हरः इति बोधयति स्थूलतः व्याख्यानं, ततः भाष्यानुसारेणस्तु इति नागेशस्य स्वीयः आशयः प्रदर्श्यते। सूत्रोदाहरणं यथाशक्ति, पूर्वसूत्रेण यथार्थत्वेन नात्र समासः शक्यः, सूत्रगृहीतेन तेन न समास इति सिद्धान्तात्, प्रकृतसूत्रे यथा इति अव्युत्पन्नः शब्दः न तु थाल् प्रत्ययान्तः इति विध्यर्थमेविदं सूत्रमिति, प्रधानाप्रधान्यायस्य नात्र प्रवृत्तिः इति निरूपणम् इत्येवमाद्याः अंशाः अत्र पाठे निरूपयिष्यन्ते। यथा सादृश्ये इति सूत्रस्य लघु व्याख्यानम् आदौ। अष्टाध्याय्यां द्वितीयाध्यायस्य प्रथमे पादे सप्तमं सूत्रमिदं यथा सादृश्ये इति, यथा असादृश्ये इति पदविभागः द्विपदं सूत्रमिदम्। अत्र न सादृश्यम् असादृश्यं तस्मिन् असादृश्ये इति नैतत्पुरुषसमासः, समर्थः पदवी इति सूत्रमत्र अधिक्रियते। प्राक्कडारात् समासः, सहसुपा, अव्ययीभावः इति सूत्राणि च अधिक्रियन्ते। अव्ययविभक्ति इत्यादि सूत्रेण प्राप्तस्य अव्ययीभावस्य नियमः अनेन क्रियते। उदाहरणं यथाशक्ति शक्तिमनतिक्रम्य इति। सादृश्ये तु न, यथा हरिः तथा हरः, हरेः उपमानत्वं यथा शब्दः यथा हरिः तथा हरः इत्युक्ते हरिहरयोः सादृश्यम् अत्र बोध्यते इति। अत्र शेखरकाराः यथा सादृश्ये असादृश्ये इति छेदः तत्रैव वर्तमानः इत्यर्थः। तथा हरः इति तथा शब्दस्य सादृश्यार्थकत्वेपि न समासः, सदृश इत्युक्तेः नियमेन प्रतियोग्याकाङ्क्षा दर्शनात् सादृश्यप्रतियोगिवाचकेनैव तद्बोधकाव्ययस्य समासात् द्योतयति इति। सामान्यस्य भेदकः यः विशेषः तद्रूपे प्रकारे थाल् इति, यद्विशेषवान् हरिः तद्विशेषवदभिन्नो हरः इति बोधे यत्तच्छब्दाभ्यां तयोरेकत्व अवगमे अर्थात् उपमानत्वप्रतीतेरिति भावः। सूत्रेऽपि सादृश्यशब्देन उपमानत्वमेव, थाल् सूत्रे सादृश्यस्य प्रकारशब्देन ग्रहणे यत्सादृश्यवान् हरिः तत्सादृश्यवान् हरः इत्येव बोधः स्यात्, न तु हरिसदृशो हरः इति शेखरकाराणां पङ्क्तयः विवरणं दीयते। सूत्रे अकारः प्रश्लिष्टोऽत्र इति, नाम यथा असादृश्ये इति, अतः असादृश्ये इति विभागः। सादृश्य भिन्ने अर्थे विद्यमानः यथा शब्दः सुबन्तेन समस्यते। सादृश्ये तु न, यथा हरिः तथा हरः इति वाक्यमेव इति। अत्र प्रश्नः,
ತಥಾ ಶಬ್ದೋಪಿ ಸಾದೃಶ್ಯಾರ್ಥಕಃ ವರ್ತತೆ ಯಥಾ ನಾಮ ಯೇನ ಪ್ರಕಾರೇಣ ಇತಿ ಸಾದೃಶ್ಯ ಅರ್ಥೆ ತಥಾ ಶಬ್ದೋಪಿ ತೇನ ಪ್ರಕಾರೇಣ ಇತಿ ಸಾದೃಶ್ಯಾರ್ಥಕಃ ತೇನ ಸುಬಂಧಸ್ಯ ಸಮಾಸಃ ಕುತೋ ನ ಇತಿ ಯಥಾಶಕ್ತಿ ಯಥಾಬಲಮಿತ್ಯತ್ರ ಯಥಾರ್ಥೆ ಯಥಾ ಅವ್ಯಯೀಭಾವಃ एवं तथार्थे तथा इत्यनेन सह अविभावः कुतो न समाधानं सदृश इत्युक्ते केन इति प्रतियोगिनः आकांक्षा भवत्येव अतः प्रतियोगितासम्बन्धेन सादृश्यान्वयिवाचकेनैव यथा इत्यादेः समासः भवति तथा शब्दार्थसादृश्यं तु भवदुक्तं सत्यं यथा शब्देन यथा सादृश्यं प्रतीयते तथा शब्देनापि सादृश्यं प्रतीयते किन्तु अनियोगिता संबंधेन हरौ अन्वेति जागृते श्रीताम् प्रतियोगिता संबंधेन सादृश्यान्वयवाचकेन यथा इत्यादि समासः यथा शक्ति यथा बलमित्यादि तथा शब्दे किं जातं सादृश्यं प्रतीयते किन्तु अनियोगिता संबंधेन तत् यथा हरिः तथा हरिः इति अनियोगिता संबंधेन हरौ अन्वेति इति हेतोः नात्र समासः हरेरुपमानत्वं यथा शब्दो द्योतयति इति कौमुदी यथा हरिस्तथा हरः इति उदाहरणं दत्वा हरेरुपमानत्वं यथा शब्दो द्योतयति इति अतः उपमानत्वं यथा शब्दवाच्यं न यथेत्यत्र थाल् अत्र प्रश्नः कः इत्युक्ते यथा इति शब्दः वर्तते नाम येन प्रकारेण इत्यस्मिन्नर्थे प्रकारे अर्थे प्रकारे वचने थाल् इति सूत्रेण थाल् प्रत्ययः प्रकारो नाम सामान्यस्य अर्थात् एकबुद्धिविषयत्वेन गृहीतस्य भेदकः प्रकारः यद्विशेषवान् हरिः तद्विशेषवदभिन्नो हरिः नाम एकबुद्धिविषयत्वेन गृहीतस्य भेदः प्रकारः यत्तच्छब्दाभ्यां नाम यद्विशेषवान् हरिः तद्विशेषवदभिन्नः हरिः इत्यत्र यत्तच्छब्दाभ्यां हरि हरगतविशेषधर्मयोः एकत्वावगमः नाम हरौ ये धर्माः हरेऽपि तद्धर्माः इति एकत्वावगमः तेन उपमानता अत्र प्रश्नः सूत्रे असादृश्ये इति पदं वर्तते नाम सादृश्येन इत्यर्थः यथा हरिः तथा हरः इत्युदाहरणे सादृश्यं द्योतयति इति वक्तव्यं जाग्रते श्रूयतां सूत्रं कथं वर्तते असादृश्ये तु यथा शब्दः न समस्यते असादृश्ये अर्थे यथा शब्दः न समस्यते अत्र यथा हरिस्तथा हरिः तत्र सादृश्यं द्योतयति इति वर्तते किन्तु तदनन्तरं दीक्षितमहाशयस्य पङ्क्तिः कथं वर्तते हरेः उपमान यथा शब्दः द्योतयति इति अत्र वस्तुतः कथं भवेद् वाक्यम् इत्युक्ते हरेः सादृश्यं यथा शब्दो द्योतयति इति किल भवेत् इति अत्र समाधानं भोः सादृश्यम् उपमानता इत्युभयमपि समानार्थकमेव इति हेतोः उपमानत्वं द्योतयति इति नाम सादृश्यं द्योतयति इत्येव अर्थातो न दोषः एतावत्पर्यन्तं दीक्षितमहाशयानुसारेण सूत्रार्थः सम्पन्नः अत्र नागेशोपाध्यायः सिद्धान्तः भाष्यानुसारेणस्तु यथा सादृश्ये इत्यस्य यथा शब्दः सुबन्तेन समस्यते सादृश्ये द्योत्ये न यथा शब्दः सुबन्तेन समस्यते सादृश्ये द्योत्ये न इत्यर्थः यथा शक्ति यथा बलम् इत्युदाहरणम् अत एव भाष्ये असादृश्ये इति किमर्थं यथा देवदत्तस्तथा यज्ञदत्तः इत्युक्तं न तु सूत्रमेव किमर्थम् इत्युक्तं यथार्थत्वेन तु न सिद्धिः यथा शक्ति यथा बलम् इत्यत्र न सिद्धिः कुतः सूत्रगृहीताव्ययेन तेन असमासात् अत्र च इदमपि ज्ञापकं न च प्रकारवचने थाला निष्पन्नस्य यथा शब्दस्य सर्वथा सादृश्यद्योतकत्वेन सूत्रोदाहरण असम्भवेति
सूत्रं व्यर्थम् इति वाच्यम्। अत्र सूत्रे अव्युत्पन्नस्य वीप्सा योग्यता पदार्थ अनतिवृत्तिबोधकस्यैव ग्रहणेन दोषात् यथाशक्ति इत्युदाहरणे तदर्थक एव सः इति शेखरपङ्क्तयः। नागेशोपाध्यायः वदन्ति नेदं नियमसूत्रम् नात्र प्रसज्य प्रतिषेधः किन्तु यथा इति विधिः। नाम यथा इत्यव्ययं सुबन्तेन सह समस्यते इति विधिः। सादृश्ये तु न असादृश्ये यथा शब्दः सुबन्तेन समस्यते सादृश्ये तु न। यथा इत्यस्य उदाहरणं यथा शक्ति यथा बलम्। एतावता इदं सूत्रं किं विधत्ते इत्युक्ते यथा इति अव्ययं सुबन्तेन सह समस्यते इत्यर्थं बोधयति। असादृश्ये नाम सादृश्ये भिन्ने एव अर्थे इति। अत्र भाष्यं प्रमाणं कथं चेत् असादृश्ये इति किमर्थम् इति प्रश्नः। यथा देवदत्तस्तथा यज्ञदत्तः यथार्थत्वेनैव पूर्वसूत्रेण यथाशक्ति इत्यादि न सिद्ध्यति। सूत्रगृहीतेन अव्ययेन तेन सूत्रेण समासो न इदमपि सूत्रं मानमत्र इत्युक्तम्। इदमपि सूत्रं मानमत्र अपि न। इतः पूर्वं पश्चाच्छब्देन तु नायं समासः ततः पश्चात् स्रंसते ध्वंसते इति भाष्यप्रयोगात् ततः सूत्रगृहीतेन अव्ययेन न समासः इत्यत्र ततः पश्चात् स्रंसते इति भाष्यकाराणां प्रयोगः प्रमाणतया दर्शितः। न केवलं तदेव प्रमाणम् इदमपि सूत्रमत्र मानं भवति। पश्चाच्छब्दस्य तु नायं समाता ततः पश्चात् इति भाष्यप्रयोगः तदपि अत्र स्वीकर्तव्यं भवति। अत्र प्रश्नः प्रकारवचने थाल् इति सूत्रेण प्रकारे अर्थे थाल् प्रत्ययः विधीयते। यच्छब्दात् थाल् प्रत्यये सति यत् थाल् वस्तुतः दकारान्तः शब्दः यद् इति तस्मात् थाल् प्रत्ययः क्रियते। थालः विभक्तिसंज्ञा वर्तते। प्राग्दिशो विभक्तिः इत्यनेन तेन विभक्ति परत्वम् आश्रित्य थाल् इति विभक्तिः तत्परत्वम् आश्रित्य त्यदादीनामः इति सूत्रेण दकारस्य स्थाने अकारः अतो इण सूत्रेण परोपे कृते या था इति। प्रकारः नाम सादृश्यं तथा च नियमेन तत्प्रतीयते एव। अतः यथा इति शब्दः अस्ति चेत् अवश्यं सादृश्यं प्रतीयते एव। अस्य प्रश्नः अतीव समीचीनः वर्तते। भवता किमुच्यते यत्र सादृश्ये अर्थे यथा शब्दः न सादृश्ये यथा शब्दः न समस् किन्तु सादृश्ये अर्थे यथा शब्दः अवश्यं भवत्येव यतोहि तस्य शब्दस्य निष्पत्तिरेव सादृश्ये अर्थे। अतः असादृश्यस्य अप्रतीत्या नाम सादृश्यमेव प्रतीयते असादृश्यस्य अप्रतीत्या सूत्रोदाहरणं न लभ्यते एव इति आक्षेपः। समाधानं वीप्सा योग्यता पदार्थ अनतिवृत्तिरूपार्थबोधकः अयं शब्दः। जाग्रते पश्यन्तु अत्र विद्यमानः यथा शब्दः न सादृश्यार्थकः। नाम अस्य आशयः कः इत्युक्ते अव्युत्पन्नं प्रातिपदिकमिदं भवदुक्तरीत्या यच्छब्दात् थाल् प्रत्ययः क्रियते चेत् प्रकारार्थः इत्युक्ते सादृश्यमवश्यं प्रतीयेत किन्तु अयं तु अव्युत्पन्नः शब्दः। अस्य अव्युत्पन्नस्य यथा शब्दस्य कः अर्थः वीप्सा योग्यता पदार्थ अनतिवृत्तिरूपः अर्थः। अतः सादृश्यार्थः अत्र नास्ति इति हेतोः यथा बलम् इत्यादिषु तत्र समासः भवत्येव। यथा शक्ति यथा बलम् इत्यादौ पदार्थ अनतिवृत्तिरूपबोधकोऽयं। यथा हरिस्तथा हरः इत्यत्र तु नैते अर्थाः प्रतीयन्ते किन्तु सादृश्यमेव इति हेतोः न तत्र समासः। अव्युत्पन्नस्य यथा शब्दस्य अत्र ग्रहणम् इति सप्रमाणं निरूप्यते। यद्यपि यथा शब्दः उपमानत्वं द्योतयति इति सकल अभियुक्तोक्तेः यद्विशेषवान् इत्यादि प्रागुक्तबोधोत्तरम् उपमानदेवदत्ता भिन्नः उपमेयो यज्ञदत्तः इति बोधः। गृहीतविशेषधर्म एव च साधारणधर्मः
ಲಕ್ಷಣಾಮೂಲಕ ವ್ಯಂಜನಾಜನ್ಯಬೋಧಸ್ಥಲೆ ಇವ ಉಭಯೋಃ ಶಾಬ್ದತ್ವಂ ಸುವಚಂ ಅತಯೇವ ಉಪಮಾನೋಪಮೇಯಯೋಃ ಸಮಾನವಿಭಕ್ತಿಗತ್ವ ಸಿದ್ಧಿ ಏವಂಚ ಪೂರ್ವಪದಾರ್ಥ ಪ್ರಾಧಾನ್ಯಾಭಾವೇನ ನಾತ್ರ ವಿಭಾವ ಸಮಾಸ ಪ್ರಸಕ್ತಿ ಯದ್ಯಪಿ ನ ಪ್ರಸಕ್ತಿ ತಥಾಪಿ ಪ್ರಸಿದ್ಧತ್ವಾತ್ ಪ್ರಕಾರವಚನಸ್ಯೈವ ಅತ್ರ ಗ್ರಹಣೆ ತತ್ ಸಾಮರ್ಥ್ಯಾತ್ ದ್ವಿಮುನಿ ಇತ್ಯಾದಾವಿವ ತದಭಾವೇಪಿ ಸಮಾಸಃ ಸ್ಯಾತ್ ಅತಃ ಅಸಾದೃಶ್ಯೇ ಇತಿ ಸೂತ್ರೇ ಕೃತಂ ತತ್ರ ಕೃತೆ ತು ತದ್ಭಿನ್ನಸ್ಯ ಅವ್ಯುತ್ಪನ್ನಸ್ಯೈವ ಅತ್ರ ಸೂತ್ರೇ ಗ್ರಹಣಂ ನ ಚ ಯಥಾಬಲಮಿತ್ಯುದಾಹರಣೆ ಪ್ರಕಾರವಾಚ್ಯತಾಲಂತಸ್ಯೈವ ಗ್ರಹಣಮಸ್ತು ಸಾದೃಶ್ಯ ಸಂಪತ್ತಿ ಇತ್ಯನೇನ ಚ ಸಮಾಸೋ ಅಸ್ತು ಇದಂಚ ಸೂತ್ರಂ ಮಾಸ್ತು ಪೂರ್ವಸೂತ್ರೇ ಯಥಾಗ್ರಹಣಂ ಚ ಮಾಸ್ತು ಇತಿ ವಾಚ್ಯಂ ನ ಚ ವಾಚ್ಯಂ ಸಮಾಧಾನೋಚ್ಯತೆ ಏತತ್ ಸೂತ್ರಾರಂಭ ಸಾಮರ್ಥ್ಯೇನ ತತ್ರ ತದಪ್ರಯೋಗಾತ್ ತತ್ರಾರ್ಥೇ ಸಾಧೋಃ ಅನ್ಯತ್ರಾರ್ಥೇ ಅಸಾಧುತ್ವಾಪತ್ತೇಶ್ಚ ಅತ್ರ ಪ್ರಶ್ನಃ ಹರೇರುಪಮಾನತ್ವಂ ಯಥಾಶಬ್ದೋ ದ್ಯೋತಯತಿ ಇತಿ ಸಕಲವೃದ್ಧೋಕ್ತಿಃ ಸಕಲಾನಾಂ ವೃದ್ಧಾನಾಂ ಉಕ್ತಿರೇಷ ಹರೇರುಪಮಾನತ್ವಂ ಯಥಾಶಬ್ದಃ ದ್ಯೋತಯತಿ ಯಥಾ ಹರಿಸ್ತಥಾ ಹರಃ ಇತ್ಯತ್ರ ಯದ್ವಿಶೇಷವಾನ್ ದೇವದತ್ತಃ ತದ್ವಿಶೇಷವದ ಭಿನ್ನೋ ಯಜ್ಞದತ್ತಃ ಇತಿ ಬೋಧಃ ತತಃ ಉಪಮಾನದೇವದತ್ತಾ ಭಿನ್ನಃ ಉಪಮೇಯೋ ಯಜ್ಞದತ್ತಃ ಇತಿ ಬೋಧೋ ಜಾಯತೆ ಉಪಮಾನೋಪಮೇಯಯೋಃ ಸಾಧಾರಣಧರ್ಮಃ ಅವಶ್ಯಕಃ ಅತ್ರ ಔಪಮ್ಯನ್ ಉಪಮಾನಂ ಉಪಮೇಯಂ ಉಭಯೋಃ ಸಾಧಾರಣಧರ್ಮಃ ಯತ್ರ ವರ್ತತೆ ತತ್ರೈವ ಸಾದೃಶ್ಯಂ ಇತಿ ಪ್ರಕೃತೆ ಗೃಹೀತಃ ಯಃ ವಿಶೇಷಧರ್ಮಃ ಯಥಾ ಹರಿಸ್ತಥಾ ಹರಃ ಇತ್ಯತ್ರ ಸ ಏವ ಸಾಧಾರಣಧರ್ಮಃ ನಾಮ ಯದ್ವಿಶೇಷವಾನ್ ಹರಿಃ ತದ್ವಿಶೇಷವದ ಭಿನ್ನಃ ಹರಃ ಇತ್ಯತ್ರ ಅಥವಾ ಯದ್ವಿಶೇಷವಾನ್ ದೇವದತ್ತಃ ತದ್ವಿಶೇಷವದ ಭಿನ್ನೋ ಯಜ್ಞದತ್ತಃ ಇತ್ಯತ್ರ ವಿಶೇಷಧರ್ಮಃ ಉಭಯೋಃ ಯಃ ವರ್ತತೆ ಸ ಏವ ಅತ್ರ ಸಾಧಾರಣಧರ್ಮಃ ಚಂದ್ರಮುಖಯೋಃ ಆಹ್ಲಾದತ್ವಂ ಯಥಾ ಚಂದ್ರೇಪಿ ಆಹ್ಲಾದತ್ವಂ ಮುಖೇಪಿ ಆಹ್ಲಾದತ್ವಂ ಸಾಧಾರಣಧರ್ಮಃ ಆಹ್ಲಾದತ್ವರೂಪಃ ತದ್ವತ್ ಅತ್ರ ವಿಶೇಷಧರ್ಮಃ ಹರಿಹರ ಇತ್ಯನಯೋಃ ಯಃ ವಿಶೇಷಧರ್ಮಃ ಈ ದೇವದತ್ತಃ ಯಜ್ಞದತ್ತಃ ಇತ್ಯನಯೋಃ ಯಃ ವಿಶೇಷಧರ್ಮಃ ಸ ಏವ ಅತ್ರ ಸಾಧಾರಣಧರ್ಮಃ ಕ್ವಚಿತ್ ಲಕ್ಷಣಾವೃತ್ತಿಮೂಲಕ ವ್ಯಂಜನಯ ಬೋಧ ಪ್ರಸಿದ್ಧಃ ಕ್ವಚಿತ್ತು ಇದಂ ಸಾದೃಶ್ಯಂ ಜಾಗ್ರತೆ ಶ್ರೀತಾಂ ಲಕ್ಷಣಾವೃತ್ತಿ ಮೂಲಬೋಧಕ ವ್ಯಂಜನಯ ತತ್ರ ಸಾದೃಶ್ಯಂ ಪ್ರತೀಯತೆ ಇತಿ ಪ್ರಸಿದ್ಧಿ ತದ್ ಯಥಾ ಸಾಧಯಂತಿ ಸಖಿ ಸುಭಗಂ ಕ್ಷಣೇ ದೂನಾಸಿ ಮಮ ಕೃತೆ ಸದ್ಭಾವ ಸ್ನೇಹ ಕರ್ಣೀಯ ಸದೃಶಂ ತಾವದ್ ವಿರಚಿತಂ ತ್ವಯಾ ಸಾಧಯಂತಿ ಸಖಿ ಸುಭಗಂ ಕ್ಷಣೇ ದೂನಾಸಿ ಮಮ ಕೃತೆ ಸದ್ಭಾವ ಸ್ನೇಹ ಕರ್ಣೀಯ ಸದೃಶಂ ತಾವದ್ ವಿರಚಿತಂ ತ್ವಯಾ ಇತಿ ಶ್ಲೋಕ ನಾಯಕಸ್ಯ ಸಮೀಪೆ ದೂತಿ ಪ್ರೇಷಿತಾ ನಾಯಿಕಯ ಸಾ ದೂತಿ ನಾಯಕಂ ಉಪಭೋಗೇನ ನಿವೃತ್ತೇಚ್ಛಂ ಚಕಾರ ನಾಯಿಕಾಯಾಃ ನಿಕಟೆ ಆಗತ್ಯ ವಸ್ತುತಃ ನಾಯಕ ಕಿಮರ್ಥಂ ಏನಾಂ ನಾಯಕಸ್ಯ ಸಕಾಶೆ ಪ್ರೇಷಿತವತಿ ಇತ್ಯುಕ್ತೆ ತಂ ನಾಯಕಂ ಆನಯ ಇತಿ ನಾಮ ಉಪಭೋಗಾರ್ಥಂ किन्तु एषा दूती किं कृतवती इत्युक्ते नायकम् उपभोगेन निवृत्तेच्छं चकार अत्र आगत्य नायिकायाः सकाशे वदति सः नायाति तदानीं तां दूतीं दृष्ट्वा नायिका उपभोगचिह्नेन तं वृत्तान्तं जानाति ओह नायकेन सह उपभोगः जातः इति तां दूतीं प्रति इदं वचनं वदति किमिति साधयन्ति सखि सुभगं क्षणे दूनासि मम कृते सद्भावस्नेह करणीय सदृशं तावद् विरचितं त्वया इति मम प्रियं रमयन्त्या त्वया शत्रुत्वम् आचरितम् इति लक्ष्यते अत्र लक्षणय तेन
कामुकविषयं सापराधत्वप्रकाशनं व्यङ्ग्यं नाम अपराधस्त्वया कृतः इत्यर्थस्तु व्यज्यते व्यञ्जनयावृत्य लभ्यते लक्षणयावृत्या किं लभ्यते मम प्रियं रमयन्त्या त्वया दूत्य शत्रुत्वमाचरितम् इति लक्षणयार्थः कामुकविषये सापराधत्वप्रकाशनं व्यञ्जनया लभ्यते तत्र व्यञ्जन न लक्षणया गतार्थ लक्षणावृत्त्या यः अर्थः तेनैव गतं किल पुनः व्यञ्जन इति तद्वत् नाम लक्षणयावृत्त्या एकः अर्थः लब्धः व्यञ्जनयावृत्त्या अपरः अर्थः लब्धः तद्वत् अत्रापि व्यञ्जना न गतार्था उभयोः विशेषबोधस्य तदभिन्नः इत्युत्तरबोधस्य च शाब्दत्वं नाम पूर्वमुक्तं यथा हरिस्तथा हरः इत्यत्र यद्विशेषवान् हरि तद्विशेषवदभिन्नः हरः इति अत्र विशेषबोधस्य तदभिन्नः इत्युत्तरबोधस्य च शाब्दत्वम् अत एव उपमानोपमेययोः अभेदान्वयादेव अत एव नाम शेखरे तयोः समविभक्तिकत्वं भवति यत्र कुत्रापि यथा देवदत्तः तथा यज्ञदत्तः देवदत्तः उपमानवाचकशब्दः यज्ञदत्तः उपमेयवाचकशब्दः अनयोः समानविभक्तिकत्वं भवति एवञ्च पूर्वपदार्थप्राधान्याभावेन अव्ययीभावस्य नात्र प्रसङ्गः एतावत् किं जातम् उभयोः अत्र अर्थः प्रतीयते समानते तदेव समविभक्तिकत्वम् इति तर्हि पूर्वपदार्थप्राधान्यं नास्ति यतोहि पूर्वपदार्थप्राधान्ये एव अविभावसमासः अत्र पूर्वपदार्थप्राधान्यं नास्ति किल अतः यथा इत्येव सूत्रं पठ्यताम् अयं सर्वोऽपि दीर्घः आक्षेपः यथा इत्येव सूत्रं पठ्यताम् असादृश्ये इति मास्तु इति अत्र प्रश्नः इत्यारभ्य एतावत् इत्थम् अत्र आक्षेपः कृतः समाधानम् उच्यते प्रसिद्धत्वात् नाम सादृश्ये अर्थे प्रसिद्धत्वात् प्रकारवचनस्यैव इत्युक्ते प्रकारार्थबोधकथालन्तस्यैव अत्र नाम यथा इति सूत्रे ग्रहणे तत्सामर्थ्यात् नाम सूत्रारम्भसामर्थ्यात् तदभावेपि अत्र जावर्ते श्रोतव्यं नाम पूर्वपदार्थप्राधान्याभावेपि समासः यथा हरिस्तथा हरः इत्यत्र स्यात् समासः स्यात् यथा द्विमुनि इत्यत्र अत्र पश्यन्तु द्वौ मुनि वंश्यौ यस्य इत्यस्मिन् अर्थे यसंख्यावंश्येन इति सूत्रेण अविभावसमासः कृतः अविभावसमासः कुत्र प्रवर्तते इत्युक्तं पूर्वपदार्थप्राधान्ये किन्तु अत्र किं जातं द्वौ मुनि वंशौ यस्य इत्युक्ते अन्यपदार्थप्राधान्यं वर्तते अथापि अत्र अविभावसमासः स्वीकृतः तद्वत् यथा हरिः तथा हरः इत्यत्र पूर्वपदार्थप्राधान्याभावेपि समासः प्राप्नोति तद्वारणार्थम् असादृश्ये इति वक्तव्यम् असादृश्ये इति निषेधे कृते तु तद्भिन्नस्य नाम थाल् प्रत्ययान्तभिन्नस्य अव्युत्पन्नस्यैव अत्र नाम यथा इति सूत्रे ग्रहणम् इति निषेधः सार्थकः भवति पुनः प्रश्नः यथा बलम् इत्यत्र थाल् प्रत्ययान्तस्य ग्रहणम् अस्तु सादृश्यसम्पत्ति इति च समासो भवतु तर्हि मास्तु अन्यदेकं सूत्रं वर्तते अव्ययविभक्ति इत्यत्र सादृश्यसम्पत्ति साकल्यान्तवचनेषु तेन सादृश्ये अर्थे समासः भवतु प्रकृतसूत्रं च मास्तु पूर्वसूत्रे यथा इति च मास्तु यथा हरिस्तथा हरः इत्यत्र पूर्वपदार्थप्राधान्याभावादेव समासः न भवति भवताम् इष्टं किं यथा हरिस्तथा हरः इत्यत्र समासः भावः अविभावसमासः अभवः सः कुत्र प्रवर्तते पूर्वपदार्थप्राधान्ये यथा हरिस्तथा हरः इत्यत्र पूर्वपदार्थप्राधान्यं नास्ति तत् अविभावसमासो न अतः इदं मास्तु इति प्रश्नः समाधानम् उच्यते एतत् सूत्रारम्भसामर्थ्येन तत्र इत्युक्ते यथा बलम् इत्यादौ
तदप्रयोगः इत्युक्ते पदार्थ अनतिवृत्ति बोधकस्य शब्दस्य न प्रयोगः प्रकारार्थे साधोः तस्य शब्दस्य पदार्थ अनतिवृत्ति वीप्साद्यर्थे साधुत्व अनापत्तिः अतः अव्युत्पन्न एव यथा शब्दः प्रकृतसूत्रे गृह्यते इति नागेशस्य सिद्धान्तः। अनन्तरम् अव्युत्पन्न यथा शब्दः अत्र सूत्रे गृह्यते इत्यत्र भाष्यं प्रमाणतया प्रदर्शितं नागेशोपाध्यायेन। इदमेव सूत्रम् अव्युत्पन्नस्य तदर्थकस्य यथा शब्दस्य सत्वे मानं तथा च भाष्ये असादृश्ये इत्युच्यते तत्रेदन्न सिद्ध्यति यथाशक्ति यथा बलं प्रकारवचने यस्थाल् तदन्तस्य सादृश्ये एव वृत्तेः इत्याशङ्क्य वीप्सावाचनो अत्र सूत्रे ग्रहणं यथाबलम् इत्युदाहरणे च ग्रहणम् इत्यर्थक उक्त्यनन्तरम् अथ यः प्रकारवचने ताल् तदन्तस्य ग्रहणं कस्मान्न भवति इति पुनः प्रश्नः कृतः। पूर्व एतावत् प्रश्नः नैव समाप्तः। अथ यः प्रकारवचने ताल् तदन्तस्य ग्रहणं कस्मान्न भवति पूर्वेण प्राप्नोति सादृश्यसम्पत्तीति इति पूर्वपक्षिणा पृष्टे सति प्रतिषेधवचनसामर्थ्यान्न भविष्यति इति समाधानमुक्तम्। अनेन किं ज्ञायते इत्युक्ते यथा सादृश्ये इति सूत्रे यथा इति शब्दः न थाल् प्रत्ययान्तः किन्तु अव्युत्पन्नोऽयं शब्दः इति स्पष्टं ज्ञायते। नानेन प्रकृतसूत्रे थालन्तस्य ग्रहणं शङ्क्यते इति वक्तुं युक्तम्। असादृश्ये इत्यस्य सूत्रे श्रवणात् स्पष्टं वर्तते। यद्यपि तद्विस्मरणेन अयं पूर्वपक्षः इत्यपि वक्तुं शक्यं तथापि पूर्वेण प्राप्नोति इत्युक्तं तेन विस्मरणम् इति शक्यते। पूर्वेण प्राप्नोति इत्यादेरसङ्गतिः तस्मात् उदाहरणे तालन्तस्य ग्रहणं नाम यथा बलं यथा शक्ति इत्यत्र तत्र सादृश्यार्थकेन समासं कृत्वा अन्यत्रार्थे प्रयोगे बाधकाभावः इत्यभिमानेन अर्थघटितं साधुत्वम् इत्यजानतः अव्युत्पन्नसत्त्वे मानञ्च अपश्यतः शङ्का इयमिति युक्तम्। प्रतिषेधवचनसामर्थ्याद् इत्युक्तं। प्रतिषेधवचने इत्यस्य प्रतिषेधयुक्त एतद्वचनसामर्थ्यात् नाम केवलं प्रतिषेधवचनं नाम असादृश्ये तावदेव न किं तर्हि प्रतिषेधवचने इत्यस्य प्रतिषेधयुक्त नाम असादृश्ये इति पदयुक्त एतद्वचनसामर्थ्य नाम सूत्रारम्भसामर्थ्यादित्यर्थः। एवञ्च अव्युत्पन्न तत्सत्त्वे अर्थघटितं सादृश्यमित्यत्र च एतदेव मानम् इति भावः। अत्र कैयटोपाध्यायस्य मतं प्रस्तुत्य तन्निराक्रियते। यत्तु प्रतिषेध इति प्रतीकमादाय प्रतिषेधसामर्थ्यात् कैयटेन उक्तं यथार्थे यदव्ययम् इति पूर्वेण एव सिद्धे समासे सादृश्यप्रतिषेधार्थत्वात् अस्य आरम्भस्य इति कैयटः। तन्न कुतः सूत्रगृहीताव्ययेन तेन सूत्रेण असमासात् नियमत्व अपेक्षया एतदर्थज्ञापकत्वस्यैव उचितत्वात् तत्र सूत्रे यथार्थशब्देन सादृश्य अग्रहणात् च पूर्वमुक्तं। तत्र सूत्रे यथाशब्देन सादृश्यं विहाय योग्यता वीप्सा पदार्थ अनतिवृत्तिः इति त्रयः एव अर्थाः गृह्यन्ते। अत एव तत्र सूत्रे सादृश्यग्रहणं चरितार्थं। सादृश्यम् इत्यर्थः यथाशब्दस्य नास्ति पूर्वसूत्रे। अत एव पुनः सादृश्यग्रहणं चरितार्थम्। अत एव भगवता भाष्यकृत सादृश्यसम्पत्ति इति प्राप्नोति इत्येव उक्तं यथार्थे प्राप्नोति इति नोक्तं। न च सादृश्यग्रहणं गुणभूतसादृश्यग्रहणार्थं लक्ष्यानुरोधेन प्रधानन्याय अप्रवृत्य उभयत्रापि तेन सिद्धेः। यथा योग्यतायाः यथार्थत्वेपि रूपस्य योग्यम् अनुरूपम् इत्यादौ तद्वदर्थकेनापि समासः तद्वत् प्रकृतेपि। अत्र
प्रकृतसूत्रस्थं भाष्यं परिशीलयामः। असादृश्ये इति किमर्थं? यथा देवदत्तस्तथा यज्ञदत्तः। असादृश्ये इत्युच्यते तत्र यदन्न सिद्ध्यति यथा आशक्ति यथा बलमिति। किं कारणं? यथेत्यव्ययं प्रकारवचने थाल् स च सादृश्ये वर्तते चेत् नैष दोषः। अयं यथा शब्दः अस्त्येव अव्युत्पन्नः प्रातिपदिकं वीप्सावाचि। अस्ति प्रकारवचने थाल् तत्र यदव्युत्पन्नं वीप्सावाचि तस्येदं ग्रहणम्। अतः प्रकारवचने थाल् तस्य ग्रहणं कस्मान्न भवति? पूर्वेण प्राप्नोति सादृश्य संपत्ति इति प्रतिषेधवचन सामर्थ्यान्न भविष्यति इति स्पष्टं वर्तते अव्युत्पन्नस्य ग्रहणम्। प्रतिषेधवचन सामर्थ्यादि प्रतीकमाद कैयटः व्याचख्यौ यथार्थे यदव्ययमिति पूर्वेणैव सिद्धे सादृश्य प्रतिषेधार्थत्वादारम्भस्य इदं न युज्यते। बहुवारमिदमागतं सूत्रगृहीताव्ययेन तेन सूत्रेण न समास इति प्रागेव निवेदितं। विधि नियम संभवे विधिरेव ज्यायान् इति विध्यर्थज्ञापकत्वमेव अत्र। किं विधिसूत्रमिदं भवति वा नियमसूत्रं भवति वा इति चेत् विधिनियम संभवे विधिरेव ज्यायान् इति परिभाषामाश्रित्य इदं सूत्रं विध्यर्थम् इत्येव वक्तव्यम्। पूर्वसूत्रे यथार्थाः योग्यता वीप्सा पदार्थाः अन्तिवृत्तयः एव न सादृश्यम् इत्यपि पूर्वमुक्तम्। अतएव तत्र सूत्रे सादृश्यग्रहणं चरितार्थम्। अतएव भाष्यकारः पूर्वेण प्राप्नोति सादृश्य संपत्ति इत्येव आह न तु यथार्थत्वेन प्राप्नोति इति। अत्र प्रश्नः यथार्थत्वेनैव सिद्धे पुनः सादृश्यग्रहणं गुणभूतेव सादृश्ये समासार्थम् इति वर्तते। नाम यत्र यथार्थत्वेन सिद्धे सादृश्यग्रहणं किमर्थमित्युक्ते गुणभूतेव यत्र सादृश्यस्य अपराधान्यं तत्रापि समासार्थं पुनः सादृश्यग्रहणम् इति। सादृश्यग्रहणस्य चारित्र्यार्थं वर्तते किल इति समाधानमुच्यते। भोः लक्ष्यानुसारेण प्रधानाप्रधानयोः प्रधानैकारसम्प्रत्ययः इति न्यायः अत्र नाश्रयते। तेन किं भवति? अप्रधानेऽपि सादृश्ये सादृश्यग्रहणेन सिद्ध्यति इति हेतोः इति पूर्वोक्तं सङ्गच्छति। तेन गुणभूतेव यथार्थत्वेनैव सिद्ध्य सादृश्यग्रहणस्य प्रागुक्तज्ञापकत्वं युज्यते। तन्न्यायस्य अत्र न प्रवृत्तिः च दृष्टान्तः अनुरूपम् इति रूपम्। अत्र अनुरूपं नाम किं? रूपस्य योग्यं। जाग्रते पश्यन्तु, रूपस्य योग्यतायामर्थे समासवितः। तर्हि योग्यता धर्मः, योग्यं धर्मी। रूपस्य योग्यम् इत्यर्थे योग्यतावदर्थकेन समासः। तद्वत् इहापि सदृशः सख्या ससखी इत्यत्र सादृश्यवति नाम सादृश्ये अर्थे विहितः समासः सादृश्यवत्यपि भवति। पूर्वसूत्रे यथार्थशब्देन तदर्थका अव्ययान्तरं गृह्यते। तदन्यदेकम् अव्ययं वर्तते। उदाहरणम् अनुरूपं। तथा च यथाशक्ति इति रूपं यथा सादृश्येति सूत्रस्य उदाहरणं। वीप्सायां यथा स्वं योग्यतायां यथा स्वं दक्षिणादानम् इति। अव्युत्पन्नं वीप्सावाचकं यदव्ययं यथा इति तस्येदं ग्रहणम् इति भाष्यम्। एवञ्च प्रकृतसूत्रं विध्यर्थमेव इति भाष्ये उपक्रम उपसंहाराभ्यां स्पष्टं लभ्यते। अनया रीत्या अस्मिन् पाठे यथा सादृश्य इति सूत्रस्य लघुव्याख्यानं, यथा हरिस्तथा हरः इत्युदाहरणं, यद्विशेषवान् हरिः तद्विशेषवदभिन्नः हरः इति बोधः इति स्थूलतः व्याख्यानं। ततः भाष्यानुसारणस्थित नागेशस्य स्वीयः आशयः दर्शितः। सूत्रोदाहरणं तु यथाशक्ति। पूर्वसूत्रेण यथार्थत्वेन नात्र समासः शक्यः, सूत्रगृहीताव्ययेन तेन न समासः इति सिद्धान्तः वर्तते। प्रकृतसूत्रे यथा इति अव्युत्पन्नः शब्दः न तु थाल् प्रत्ययान्तः। विध्यर्थमेव इदं सूत्रं। प्रधानाप्रधानयोः प्रधानैकारस्य न्यायः अत्र न प्रवर्तते। तेन अप्रधानेऽपि सादृश्ये भवत्येव इति हेतोः सादृश्यत्र यद् ज्ञापकत्वमुक्तं तत् सङ्गच्छतेव इत्येवमाद्याः अंशाः अत्र पाठे विस्तरेण अधीताः इति शम्।